श्रीगुरुभ्यो नमः। श्री महात्रिपुरसुन्दरी समेत श्री चन्द्रमौळीश्वराय नमः। श्री कांची कामकोटि पीठाधिपति जगद्गुरु श्री शंकराचार्य श्री चरणयोः प्रणामाः। स्वस्ति श्रीमदखिल भूमण्डलालङ्कार त्रयत्रिंशत् कोटि देवता सेविता श्री कामाक्षी देवी सनाथा श्रीमदे काम्रनाथा श्री महादेवी सनाथा श्री हस्तिगिरिनाथा साक्षात्कार परमाधिष्ठान सत्यव्रत नामांकित कांची दिव्य क्षेत्रे गायत्रं छन्दं परमात्मं स्वरूपं सायुज्यं विनियोगम् आयातु वरदा देवी अक्षरं ब्रह्म संहितम् गायत्रीं छन्दसां मातेदं ब्रह्म जुषस्व मे। यो वैदां ब्रह्मणो वेदामृतेनावृतां पुरीं तस्मै ब्रह्मजं ब्रह्माचार्यकीर्तिं प्रजां तदुः भागधेयेनैवेनं प्रणयति ब्राह्मणायतेयमुद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिदेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविब्राह्मणे वदन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्नास्तीर्थे वेदा एव देवता प्रीणाति पर्याप्त्यानन्तरायाय सर्वस्तोमोतिरात्रमुत्तममहद्भवति सर्वस्याद्ये सर्वसिद्ध्ये सर्वमेव तेनाप्नोति सर्वं चेति भवति सदा మూడవ మాసం సహస్రగాయత్రి జపం ఇదే విధంగా నిరంతరాయంగా పరంపరాగతంగా ప్రార్థిస్తున్నాం. అందరూ